आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्र शनिभ्यश्च राहवे केतवे नमः। जपाकुसुम संकासं काश्यपेयं महाद्युतिं तमूरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। दधिशङ्खतुषाराभं क्षीरार्णवसमुद्भवम् शशिनं सोमं शंभोर्मुकुटभूषणं। धरणीगर्भसंभूतं विद्युत्कांति समप्रभं कुमारं शक्तिहस्तं तं मंगलं प्रणमाम्यहम्। श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्य गुणोपेतं तं बुधं प्रणमाम्यहम्। देवानां च ऋषीणां च गुरुं कांचन सन्निभं मन्तं त्रिलोकेशं तं नमामि बृहस्पतिम्। हिमकुन्दमृणालाभं दैत्यानं परं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। समाभासं रविपुत्रं यमाग्रजं छायामार्ताण्डसंभूतं तं नमामि शनैश्चरम्। अर्थकायं महावीरं चन्द्रादित्याविमर्दनम् गर्भसंभूतं तं राहुं प्रणमाम्यहम्। पलाशपुष्पासंकाशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। इति व्यासामुखोद्गीतं यः पठेत्सु नमाहितः दिवावाय दिवारात्रौ विघ्नशान्तिर्भविष्यति नरनारी नृपाणां च भवेद्दुः स्वप्ननाशनं ऐश्वर्यमतुलं तेषामारोग्यं पुष्टिवर्धनं ग्रहनक्षत्रजा पीडास्तस्कराग्नि समुद्भवः ताः सर्वः प्रसमं यान्ति व्यासो ब्रूते न शंसय। इति व्यास विरचितं नवग्रहस्तोत्रं सम्पूर्णम्। आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्र शनिभ्यश्च राहवे केतवे नमः।
जपा कुसुम संकासम काश्यपेयम महाद्युतिम तमोरिम सर्व पापग्नम प्रणतोस्मि दिवाकरम। दधि शंख तुषाराभम क्षीरार्णव समुद्भवम् नमामि शशिनं सोमं शंभोर्मुकुटभूषणम्। धरणी गर्भ संभूतं विद्युत्कांति समप्रभं कुमारं शक्तिहस्तं तं मंगलं प्रणमाम्यहम्। प्रियंगुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम्। ऋषीणां च गुरुं कांचन सन्निभं बुद्धिमन्तं त्रिलोकेशं तं नमामि बृहस्पतिम्। प्रवक्तारं भार्गवं प्रणमाम्यहम्। नीलांजन समाभासं रविपुत्रं यमग्रजं छाया मातांड संभूतं तं नमामि शनैश्चरम्। अर्थकायं महावीरं चंद्रादित्या विमर्दनं सिंहिका गर्भसंभूतं तं राहुं प्रणमाम्यहम्। पलाशपुष्पासंकाशं तारकाग्रहमस्तकम् रौद्रम रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। इति व्यासामुखोद्गीतं यः पठेत्सु नमाहितः दिवावाय दिवारात्रौ विघ्नशान्तिर्भविष्यति नरनारी नृपाणां च भवेद्दुः स्वप्ननाशनम् ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनम्। ग्रहनक्षत्रजा पीडास्तस्कराग्नि समुद्भव तासर्वः प्रसमं यान्ति व्यासो ब्रूते न शंसय। इति व्यास विरचितं नवग्रहस्तोत्रम् संपूर्णम्। आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्र शनिभ्यश्च राहवे केतवे नमः। कुसुम संकासं काश्यपेयं महाद्युतिं तमोरिं सर्व पापग्नं प्रणतोस्मि दिवाकरम्।
तुषाराभम् क्षीरार्णवसमुद्भवम् नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम् गर्भसंभूतं विद्युत्कांति समप्रभं कुमारं शक्तिहस्तं तं मंगलं प्रणमाम्यहं प्रियंगु कलिकाश्यामं रूपेण प्रतिमं बुधं गुणोपेतं अम्बुधं प्रणमाम्यहम् देवानां च ऋषीणां च गुरुं कांचन सन्निभं बुद्धिमन्तं त्रिलोकेशं तं नमामि बृहस्पतिम् प्रवक्तारं भार्गवं प्रणमाम्यहम् नीलाञ्जनसमाभासं रविपुत्रं यमग्रजं छायामार्ताण्डसम्भूतं तं नमामि शनैश्चरम् अर्थकायं महावीरं चंद्रादित्या विमर्दनं सिंहिका गर्भसंभूतं तं राहुं प्रणमाम्यहम् पलाशपुष्पासंकाशं तारकाग्रहमस्तकम् रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति व्यासामुखोद्गीतं यः पठेत्सु नमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति नरनारी नृपाणां च भवेद्दुः स्वप्ननाशनम् ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनम् ग्रहनक्षत्रजा पीडास्तस्कराग्नि समुद्भव ताः सर्वः प्रसमं यान्ति व्यासो ब्रूते न संशय इति व्यास विरचितं नवग्रहस्तोत्रम् संपूर्णम् आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्र शनिभ्यश्च राहवे केतवे नमः जपाकुसुमसंकाशं काश्यपेयं महाद्युतिं तमूरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् दधिशङ्खतुषाराभं क्षीरार्णवसमुद्भवम् शशिनं सोमं शम्भोर्मुकुटभूषणम्
సంభూతం విద్యుత్కాంతి సమప్రభం కుమారం శక్తిహస్తం తం మంగళం ప్రణమామ్యహం ప్రియంగు కలికాశ్యామం రూపేణ ప్రతిమం బుధం గుణోపేతం అంబుధం ప్రణమామ్యహం దేవానాం చ ఋషీణాం చ గురుం కాంచన సన్నిభం బుద్ధిమంతం త్రిలోకేశం తం నమామి బృహస్పతిం ముఖోద్గీతం యః పఠేత్సు నమాహితః దివావాయ దివారాత్రౌ విఘ్నశాంతిర్భవిష్యతి నరనారీ నృపాణాం చ భవేద్దు స్వప్ననాశనం ఐశ్వర్యమతులం తేషాం ఆరోగ్యం పుష్టివర్ధనం గ్రహనక్షత్రజః పీడాస్తస్కరాగ్ని సముద్భవః తాసర్వః ప్రసమం యాంతి వ్యాసో బ్రూతేన శంసయ ఇతి వ్యాస విరచితం నవగ్రహ స్తోత్రం సంపూర్ణం ఆదిత్యాయ చ సోమాయ మంగళాయ బుధాయ చ గురు శుక్ర శనిభ్యశ్చ రాహవే కేతవే నమః జపాకుసుమ సంకాశం కాశ్యపేయం మహాద్యుతిం తమూరిం సర్వ పాపఘ్నం ప్రణతోస్మి దివాకరం దధి శంఖ తుషారాభం క్షీరార్ణవ సముద్భవం నమామి శశినం సోమం శంభోర్ముకుటభూషణం
मृत्तिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्य गुणोपेतं तं बुधं प्रणमाम्यहम्। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभम् मन्तं त्रिलोकेशं तं नमामि बृहस्पतिम्। हिमकुन्दमृणालाभं दैत्यानं परं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। समाभासं रविपुत्रं यमग्रजं छायामार्ताण्डसम्भूतं तं नमामि शनैश्चरम्। अर्थकायं महावीरं चन्द्रादित्याविमर्दनम् गर्भसंभूतं तं राहुं प्रणमाम्यहम्। पलाशपुष्पासंकाशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। इति व्यासामुखोद्गीतं यः पठेत्सु न माहितः दिवा वा यदिवा रात्रौ विघ्नशान्तिर्भविष्यति नरनारीनृपाणां च भवेद्दुः स्वप्ननाशनम् ऐश्वर्यमतुलं तेषामारोग्यं पुष्टिवर्धनं ग्रहनक्षत्रजा पीडास्तस्कराग्नि समुद्भवः ताः सर्वः प्रसमं यान्ति व्यासो ब्रूते न शंसय। इति व्यास विरचितं नवग्रहस्तोत्रं सम्पूर्णम्। आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्र शनिभ्यश्च राहवे केतवे नमः। जपाकुसुम संकासं काश्यपेयं महाद्युतिं तमूरिं सर्वपापग्नं प्रणतोऽस्मि दिवाकरम्। दधिशङ्खतुषाराभं क्षीरार्णवसमुद्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभम् शक्तिहस्तं तं मंगलं प्रणमाम्यहम्। प्रियंगुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्य गुणोपेतं तं बुधं प्रणमाम्यहम्।
ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिमन्तं त्रिलोकेशं तं नमामि बृहस्पतिम्। इति व्यासामुखोद्गीतं यः पठेत्सु न माहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति नरनारी नृपाणां च भवेद्दुः स्वप्ननाशनं ऐश्वर्यमतुलं तेषामारोग्यं पुष्टिवर्धनं ग्रहनक्षत्रजा पीडास्तस्कराग्निसमुद्भवः ताः सर्वः प्रसमं यान्ति व्यासो ब्रूते न शंसय। इति व्यास विरचितं नवग्रहस्तोत्रं सम्पूर्णम्। आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्र शनिभ्यश्च राहवे केतवे नमः। जपा कुसुम संकाशं काश्यपेयं महाद्युतिं तमूरिं सर्वपापग्नं प्रणतोऽस्मि दिवाकरम्। दधि शंख तुषाराभं क्षीरार्णवसमुद्भवम् शशिनं सोमं शंभोर्मुकुटभूषणम्। धरणी गर्भसंभूतं विद्युत्कांति समप्रभं कुमारं शक्तिहस्तं तं मंगलं प्रणमा। श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्य गुणोपेतं तं बुधं प्रणमाम्यहम्। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं मन्तं त्रिलोकेशं तं नमामि बृहस्पतिम्।
गीतं यः पठेत्सु नमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति नरनारी नृपाणां च भवेद्दुः स्वप्ननाशनम् ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनं ग्रहनक्षत्रजा पीडास्तस्कराग्नि समुद्भवः सर्वः प्रसमं यान्ति व्यासो ब्रूते न शंसय इति व्यास विरचितं नवग्रहस्तोत्रं संपूर्णम् आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्र शनिभ्यश्च राहवे केतवे नमः कुसुम संकासं काश्यपेयं महाद्युतिं तमूरिं सर्वपापग्नं प्रणतोस्मि दिवाकरं दधिशंखतुषाराभं क्षीरार्णवसमुद्भवम् शशिनं सोमं शंभोर्मुकुटभूषणम् धरणीगर्भसंभूतं विद्युत्कांति समप्रभं कुमारं शक्तिहस्तं तं मंगलं प्रणमा श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्य गुणोपेतं तं बुधं प्रणमाम्यहम् देवानां च ऋषीणां च गुरुं कांचन सन्निभम् मन्तं त्रिलोकेशं तं नमामि बृहस्पतिम् हिमकुन्दमृणालाभं दैत्यानं परं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम् Thank you.
समाभासं रविपुत्रं यमग्रजं छायामार्ताण्डसम्भूतं तं नमामि शनैश्चरम्। अर्थकायं महावीरं चन्द्रादित्या विमर्दनं सिंहिका गर्भसम्भूतं तं राहुं प्रणमाम्यहम्। पलाशपुष्पासंकाशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। इति व्यासामुखोद्गीतं यः पठेत्सु नमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति नरनारी नृपाणां च भवेद्दु स्वप्ननाशनम्। ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनं ग्रहनक्षत्रजा पीडास्तस्कराग्नि समुद्भव ताः सर्वः प्रसमं यान्ति व्यासो ब्रूते न शंसय। इति व्यास विरचितं नवग्रहस्तोत्रम् संपूर्णं। आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्र शनिभ्यश्च राहवे केतवे नमः। जपाकुसुम संकाशं काश्यपेयं महाद्युतिं तमूरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। दधिशङ्खतुषाराभं क्षीरार्णवसमुद्भवम् शशिनं सोमं शंभोर्मुकुटभूषणं। धरणीगर्भसंभूतं विद्युत्कांति समप्रभं कुमारं शक्तिहस्तं तं मंगलं प्रणमाम्यहम्। श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम्। देवानां च ऋषीणां च गुरुं कांचन सन्निभम् मन्तं त्रिलोकेशं तं नमामि बृहस्पतिम्। हिमकुन्दमृणालाभं दैत्यानं परं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। समाभासं रविपुत्रं यमग्रजं छायामार्ताण्डसम्भूतं तं नमामि शनैश्चरम्।
गर्भसम्भूतं तं राहुं प्रणमाम्यहम्। पुष्पासंकाशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। इति व्यासामुखोद्गीतं यः पठेत्सु नमाहितः दिवावाय दिवारात्रौ विघ्नशान्तिर्भविष्यति नरनारी नृपाणां च भवेद्दु स्वप्ननाशनम् ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनं ग्रहनक्षत्रजा पीडास्तस्कराग्नि समुद्भव तासर्वः प्रसमं यान्ति व्यासो ब्रूते न संशय। इति व्यास विरचितं नवग्रहस्तोत्रम् संपूर्णम्। आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्र शनिभ्यश्च राहवे केतवे नमः। कुसुम संकासं काश्यपेयं महाद्युतिं तमूरिं सर्वपापग्नं प्रणतोऽस्मि दिवाकरम्। दधिशङ्खतुषाराभं क्षीरार्णवसमुद्भवम् शशिनं सोमं शम्भोर्मुकुटभूषणम्। धरणी गर्भसम्भूतं विद्युत्कान्ति समप्रभं कुमारं शक्तिहस्तं तं मंगलं प्रणमा। श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम्। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभम् मन्तं त्रिलोकेशं तं नमामि बृहस्पतिम्। हिमकुन्दमृणालाभं दैत्यानं परं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। समाभासं रविपुत्रं यमग्रजं छायामार्ताण्डसम्भूतं तं नमामि शनैश्चरम्। अर्थकायं महावीरं चन्द्रादित्याविमर्दनम् गर्भसम्भूतं तं राहुं प्रणमाम्यहम्।
आकाश पुष्पा संकाशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। इति व्यासामुखोद्गीतं यः पठेत्सु नमाहितः दिवावाय दिवारात्रौ विघ्नशान्तिर्भविष्यति नरनारीनृपाणां च भवेद्दुः स्वप्ननाशनम् ऐश्वर्यमतुलं तेषामारोग्यं पुष्टिवर्धनं ग्रहनक्षत्रजा पीडास्तस्कराग्निसमुद्भवः ताः सर्वः प्रसमं यान्ति व्यासो ब्रूते न शंसय। इति व्यास विरचितं नवग्रहस्तोत्रं संपूर्णम्। आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्र शनिभ्यश्च राहवे केतवे नमः। कुसुम संकाशं काश्यपेयं महाद्युतिं तमूरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। दधिशङ्खतुषाराभं क्षीरार्णवसमुद्भवम् शशिनं सोमं शंभोर्मुकुटभूषणम्। धरणीगर्भसंभूतं विद्युत्कांति समप्रभं कुमारं शक्तिहस्तं तं मंगलं प्रणमा। श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम्। देवानां च ऋषीणां च गुरुं कांचन सन्निभम् मन्तं त्रिलोकेशं तं नमामि बृहस्पतिम्। हिमकुन्दमृणालाभं दैत्यानं परं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। समाभासं रविपुत्रं यमाग्रजं छायामार्ताण्डसंभूतं तं नमामि शनैश्चरम्। अर्थकायं महावीरं गर्भसंभूतं तं राहुं प्रणमाम्यहम्। पलाशपुष्पा संकाशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। इति व्यासामुखोद्गीतं यः
पठेत्सु नमाहितः दिवावाय दिवारात्रौ विघ्नशान्तिर्भविष्यति नरनारी नृपाणां च भवेद्दु स्वप्ननाशनं ऐश्वर्यमतुलं तेषामारोग्यं पुष्टिवर्धनं ग्रहनक्षत्रजा पीडास्तस्कराग्नि समुद्भवः ताः सर्वः प्रसमं यान्ति व्यासो ब्रूते न संशय इति व्यास विरचितं नवग्रहस्तोत्रं संपूर्णम्।